नमो नमः। भवतां समेषां ज्योतिषशास्त्रानुरागिणाम् अध्येतॄणां छात्राणां जिज्ञासूनाम् अत्र अस्याम् ई-पाठशालायां हार्दिकं स्वागतम् अभिनन्दनं च अस्ति। अद्य अस्माकं पठितव्यः विषयः वर्तते भुजकोट्यादीनां साधनम्। ज्योतिषगणितविषये निर्धारिते तृतीयपत्रे अयं षोडशः पाठः वर्तते। तत्र सिद्धान्तशिरोमणिग्रन्थस्य त्रिप्रश्नाधिकारमधिकृत्य अस्य भुजकोटिसाधनस्य चर्चा अत्र विधीयते। जानन्ति भवन्तः ज्योतिषशास्त्रं ग्रहगणितशास्त्रम्। सर्वेषां ग्रहाणां ज्ञानं गणितरीत्या एव भवति। गणितं विना किमपि साधयितुं न शक्यते। अतः उच्यते ज्योतिषशास्त्रफलं पुराणगणकैः आदेश इत्युच्यते। नूनं लग्नबलाश्रितः पुनरयं तत्स्पष्टखेटाश्रयं ते गोलाश्रयिनोऽन्तरेण गणितं गोलोऽपि न ज्ञायते। तस्माद्यो गणितं न वेत्ति स कथं गोलादिकं यास्यति। अतः गणितम् एव गोलस्य मूलं वर्तते। तत्र गणितमपि द्विविधमस्ति। सामान्यतया एकम् अङ्कबीजगणितमस्ति, द्वितीयं तावत् ज्यामितिप्रधानमस्ति। मुख्यतया त्रीणि गणितानि सन्ति: अङ्कगणितं, बीजगणितं, ज्यामितिगणितं। विविधानां विषयाणां साधनाय अस्माभिः ज्यामितिगणितस्य प्रयोगः विधीयते। तस्मिन् ज्यामितिगणिते भुजकोट्यादीनां साधनं महत्वपूर्णं वर्तते। भुजः, कोटिः, कर्णश्च एते अवयवाः कस्मिन्नपि त्रिभुजे भवन्ति। तत्र केन प्रकारेण अस्माभिः भुजकोट्यादीनां साधनं कर्तव्यम् इति ज्ञानम् अस्य अध्यायस्य केन्द्रभूतं वर्तते। अस्य अध्यायस्य अध्ययनस्य कानि उद्देश्यानि तत्र वक्तुं शक्यते अस्माभिः। ब्रह्माण्डस्य स्वरूपज्ञानं भुजकोटिज्ञानेन भवितुमर्हति। भुजकोट्यादीनां साधने तेषां स्वरूपप्रतिपादने च छात्राः समर्थाः भविष्यन्ति। ग्रहाणां केन्द्रादीनां साधनेऽपि छात्रेषु नैपुण्यं समागमिष्यति। ग्रहाणां राश्यंशादिवशात् पदज्ञाने, पदज्ञानात् पदजनित भुजकोट्यादीनां स्वरूपविषये च दक्षता समागमिष्यति। वस्तुतः जानन्ति भवन्तः ग्रहाणां भ्रमणं गोलीयमार्गे भवति। तस्मिन् गोलीयमार्गे अस्माभिः कस्यापि वृत्तस्य 4 विभागाः विधीयन्ते। ताः गोलवृत्तव्यवस्थाः अस्माभिः पदरूपेण व्यवह्रियन्ते। एकस्मिन् गोले 60 अंशाः भवन्ति, अर्थात् सर्वेषां भागानां 90% मानं भवति। अतः प्रत्येकस्मिन् पदे कथं कया रीत्या ग्रहः चलति, कथं भुजकोटिगणना अस्माभिः कर्तव्या इति विचारः अस्माभिः अस्मिन् अध्याये विधीयते। तत्र पश्यन्तु भवन्तः, अनन्तेऽस्मिन् ब्रह्माण्डे अनन्तगतियुक्तगतिहीनपिण्डाश्च विविधाः सन्ति, येषां प्रभावः भूमौ आपतति। तेषु ये गतियुक्तपिण्डाः ते ग्रहपदवाचकाः, ये च गतिविहीनपिण्डाः ते नक्षत्रपदवाचकाः। गच्छन्तीति ग्रहाः किंवा स्थिराणि नक्षरन्तीति नक्षत्रपदवाचकाः भवन्ति। नक्षत्राणि स्थिराणि, परञ्च ग्रहाः स्वस्वकक्षायां स्वस्वदैनन्दिनगत्या भ्रमन्ति। तेषां कक्षानाम् ऊर्ध्वतिर्यगरेखाभिः गोलीय अवयवानां सम्पातात् अनेकानि गोलीयरैखिकक्षेत्राणि उत्पन्नानि भवन्ति। अतएव आचार्य भास्करेण उक्तं, पटो यथा तन्तुभिरूर्ध्वतिर्यग रूपैर्निबद्धोऽत्र तथैव गोलः। अर्थात येन प्रकारेण ऊर्ध्वतिर्यग तन्तुभिः पटस्य निर्माणं भवति, तेनैव प्रकारेण
ऊर्ध तिर्यक खगोल भगोल अवयवानां संपातात् गणितीय ब्रह्मांडस्य निर्माणं भवति, येन येषाम् अनुरोधेन ग्रहाणां गति स्थिति मानादीनां ज्ञानमस्माभिः सारल्येन कर्तुं शक्यते। यदि उदाहरण स्वरूपेण पश्यन्तु, अस्मिन् क्षेत्रे अस्माभिः एकस्मिन् क्षेत्रे एव विविधानि वृत्तानि भवन्ति। तत्र नाडीवृत्तम् अस्ति, क्रान्तिवृत्तम् अस्ति, अहोरात्रवृत्तम् अस्ति, विविधानि वृत्तानि सन्ति। ध्रुवात् नाडीवृत्तस्य निर्माणं, कदम्बात् क्रान्तिवृत्तस्य निर्माणं, द्विज्याचापात् अहोरात्रवृत्तस्य निर्माणं। तेषां सर्वेषां महद्वृत्तानां लघुवृत्तानां परस्परं संयोगः भवति, अतः विविधानि क्षेत्राणि उत्पद्यन्ते। पातस्य स्वरूपमपि अतएव उच्यते, यतोहि यदा कस्यापि पंचताराग्रहस्य अथवा चन्द्रस्य कक्षायाः संपातः सूर्यकक्षया सह भवति, तदानीं पातस्य उत्पत्तिः भवति। अतः रेखाणां वृत्तानां संयोगात् अनेकानि सजातीय विजातीय त्रिभुजानि उत्पन्नानि भवन्ति। अत्र स्पष्टमेव अस्माभिः प्रतीयते क्षेत्रावलोकनेन यत् ग्रहाणां गणना कथं भवेत् इत्यस्य कृते तेषां भ्रमणमार्गस्य कल्पना कृता अस्ति। तेषां भ्रमणमार्गे अनुपातेन तेषां मध्यस्थितिम् आनीय तदनुरोधेन मन्दशीघ्रोच्चादीनाम् आनयनं क्रियते। अतः मन्दकेन्द्रं प्रसाद्य भुजकोट्यादीनाम् आनयनं विधाय तदनुरोधेन फलमानीय ग्रहेषु संस्कृते सति ग्रहाः स्फुटत्वं यान्ति। अतः फलानयनार्थं भुजकोट्यादीनां ज्ञानम् अवश्यमेव कर्तव्यम्। तत्र कोऽयं भुजः कोऽयं कोटिः इति अस्माभिः सर्वप्रथमतया विचारणीयः। जानन्ति भवन्तः कस्मिन्नपि त्रिभुजे त्रयः अवयवाः, तत्त्रिभुजं रैखीयं भवतु, तत्त्रिभुजं गोलीयं भवतु, तत्त्रिभुजं चापीयं वा भवतु। प्रथमः भुजः, द्वितीयः कोटिः, तृतीयः कर्णः। को नाम भुजः, का नाम कोटिः, कश्च कर्णः इति अस्माभिः अस्मिन् क्षेत्रे ज्ञातुं शक्यते। यस्मिन् आधारत्वेन यः भवति स भुजः भवति, लम्बत्वेन यः भवति सा कोटिः भवति। अनयोः वर्गयोगमूलं कर्णः, अर्थात् कोटिशीर्षात् भुजशीर्षं यावत् या रेखा गता भवति सा कर्णरेखा भवति। अनयोः वर्गमूलम् अर्थात् भुजकोट्योः वर्गमूलेन तस्य आनयनम् अस्माभिः कर्तुं शक्यते। तत् बौद्धायनसूत्रम् आधुनिके पैथागोरस् प्रमेय नाम्ना इदं सूत्रं वर्तते। परञ्च ग्रहाणयने येषां भुजकोट्यादीनां चर्चा कृता अस्ति सा परिभाषिका पारिभाषिका अस्ति। यथा एकस्मिन् वृत्ते 4 पदानि भवन्ति, प्रत्येकस्य पदस्य मानं 90 भवति। अतः प्रत्येकस्मिन् पदे अस्माभिः भुजकोटिज्ञानं भिन्न भिन्न रीत्या क्रियते। सूर्यसिद्धान्ते उक्तमस्ति, गताद् भुजज्या विषमे युग्मे गम्यात् पदे भवेत्, युग्मे तु गम्यात् बाहुज्या कोटिज्या तु गताद् भवेत्। अयं तावत् सिद्धान्तः वर्तते। अर्थात् प्रथमे तृतीये पदे गतचापस्य ज्या भुजज्या भवति, गम्यज्या कोटिः भवति। द्वितीये चतुर्थे पदे गम्यज्या भुजज्या गतज्या च कोटिः भवति। अर्थात् विषमे पदे गतचापस्य ज्या भुजज्या भवति, एवं च समे पदे गतचापस्य ज्या भुजज्या भवति। एवं प्रकारेण गतगम्ययोः पदयोः विन्यासेन भुजकोट्योः ज्ञानं विधीयते। तत्र कया रीत्या अस्य विचर्चा कर्तव्या, अयमेव अस्मिन् पाठे विचारणीयः विषयः। प्रसंगानुसारेण विविधानां तावत् नवीनानां पारिभाषिकशब्दानाम् अत्र अस्मिन् अध्याये चर्चा वर्तते। प्रथमपदमस्ति ज्या। का नाम ज्या इति विचार्यते। सामान्यतया प्रान्तद्वयगतरेखा जीवा चापस्य कथ्यते। सा जीवा प्रान्तद्वयसम्बद्धा।
परंतु ज्योतिष शास्त्रे अस्माकं ग्रह परंपरायां ज्यापदस्य अर्थः विशिष्टः वर्तते। चापस्य एक प्रान्तात् अन्य प्रान्तगत केंद्र रेखोपरि कृतो लम्बः तस्य चापस्य ज्या भवति। वस्तुतः ज्या पूर्णज्या अर्धज्या। अत्र ज्या द्विविधा अस्ति, एका पूर्णज्या एका अर्धज्या। ज्योतिषशास्त्रे यदि अस्माभिः पूर्णज्या कथ्यते तदानीं तस्य अर्थः भवति जीवा, यदि अर्धज्या कथ्यते तर्हि तस्य अर्थः भवति ज्या। अतः ज्योतिषशास्त्रे अर्धज्यैव कथनेन ज्यायाः ज्ञानं भवति। किमर्थम् इत्युक्ते आचार्य भास्करेण प्रोक्तम् अर्धज्याग्रे खेचरो मध्यसूत्रात् तिर्यक् संस्थो जायते येन तेन अर्धज्यैव ज्याभिधानात्र वेद्या। सर्वेषां ग्रहाणां तावत् अर्धज्यैव साधनम् अस्माभिः विधीयते। अतः ज्योतिषशास्त्रे चापस्य एक प्रान्तात् अन्य प्रान्तगत रेखा तस्य चापस्य ज्या न भवति, अर्धज्यैव अस्माभिः ज्यापदेन गृह्यते इति सर्वैः मनसि ध्येयः। अपरः मध्यमग्रहः कल्पकुदिनैः कल्पीयग्रहभगणः समायाति, तर्हि अहर्गणेन किमिति अनुपातेन अस्माभिः मध्यमग्रहः साध्यते। मध्यमग्रहः भास्कराचार्यमतानुसारेण क्षितिजासन्नकालिकः भवति। द्विचरचक्रहतो दिनसञ्चयः वाहृतो भगणादिफलङ्ग्रहः दशशिरः पुरिमध्यम भास्करे क्षितिजसन्निधिगे सति मध्यमः। अयं नियमः अस्ति। अनेन नियमेन मध्यमग्रहस्य ज्ञानं भवति। अपरं मन्दोच्चमस्ति। मन्दोच्चं किं भवति जानन्ति भवन्तः? ग्रहाः प्रतिवृत्ते भ्रमन्ति, यस्य केन्द्रं भूकेन्द्रात् अन्यत्र भवति। अतः यस्मिन् वृत्ते मध्यमग्रहः भवति भ्रमति तत् मन्दप्रतिवृत्तम्। अत्र यो बिन्दुः भूकेन्द्रात् दूरतरप्रदेशे स्थितः तस्य मन्दोच्चसंज्ञा भवति। व्यावहारिक दृष्ट्या यस्मात् स्थानात् ग्रहस्य अधिकतमा दूरिः भूकेन्द्रात् महत्तमा भवति तत्स्थानं मन्दोच्चं भवति। विषयान्तरेण यदि वक्तुं शक्नुमः तर्हि यत्र गत्वा ग्रहस्य दूरत्वं परमाधिकं गतिश्च परमाल्पा तत्स्थानं मन्दोच्चस्थानम्। अर्थात् भूकेन्द्रात् ग्रहस्य दूरत्वं परमाधिकं ग्रहस्य गतिः परमाल्पा भवति, तदानीम् अस्माभिः वक्तुं शक्यते यत् अयं ग्रहः मन्दोच्चस्थाने वर्तते। अतः मन्दोच्चस्य ज्ञानम् अस्माभिः अनया रीत्या कर्तुं शक्यते। तत्र अस्माभिः यदि भुजस्य ज्ञानं कर्तव्यं तर्हि क्षेत्रे अस्माभिः क्षेत्रे गन्तुं शक्यते। क्षेत्रे या अस्माभिः ज्या भवति सा तस्य पदस्य ज्या भवति, या कोटिः भवति सा कोटिः भवति। ज्याकोट्योः ज्ञानं चतुर्षु पदेषु चतुर्धा एकं वृत्तं चतुर्धा समरूपेण विभज्य अस्माभिः तस्य ज्ञानं क्रियते। यत्र ग्रहः भवति तस्मात् ग्रहस्थानात् अस्माभिः केन्द्रगामिन्यां रेखायां यदि लम्बः क्रियते तदानीं तस्य चापस्य केन्द्रात् समारभ्य उत्थृतस्य चापस्य ज्यामानं समायाति। तथैव द्वितीयपदे केन्द्रात् यावन्मितः ग्रहः अग्रे गतः वर्तते तावन्मितः तस्य ग्रहस्य भुजमानं भवति। सूर्यसिद्धान्तरीत्या तु अस्माभिः ज्ञातव्यं प्रथमपदे कोटिः गम्या गता भवति, भुजः गम्यः भवति। द्वितीये पदे भुजः गतः भवति, कोटिः गम्या भवति। अनेन प्रकारेण तृतीयपदे कोटिः गता भवति, भुजः गम्यः भवति। चतुर्थे पदे भुजः गम्यः भवति, कोटिः गता भवति। तत्र कोटिः गम्या भवति। एवं प्रकारेण पदानां व्यवस्था कृता अस्ति। अतः अस्माकं कृते ज्योतिषशास्त्रे भुजस्य परिभाषा अस्ति यत् भुजस्य केन्द्रात् ग्रहं यावत् यस्थानं तत्तु अस्माभिः उच्चपदेन व्यवह्रियते तस्य ज्यामानम् अस्माभिः भुजकोटिरूपेण व्यपदिश्यते।
विषयस्मिन् आचार्य भास्करेण सिद्धांत शिरोमणेः गणिताध्याये वर्णितं मृदुच्चेन हीनो ग्रहो मंदकेन्द्रं चलोच्चं ग्रहोणं भवेच्छीघ्रकेन्द्रं तुलाजादिषटके फलं स्वर्णमेवं मृदुज्ञेयमस्माद् विलोमं च शीघ्रं त्रिभिर्भैः पदं तानि चत्वारि चक्रे क्रमात् स्याद् युगयुग्म संज्ञा च तेषाम् अयुग्मे पदे यातमैष्यं तु युग्मे भुजो बाहुहीनं त्रिभं कोटिरुक्ता ये दोः कोट्योः स्तः क्रमज्ये तदूने त्रिज्ये तेवा कोटिरोदुत्क्रमज्ये ये दोः कोट्योरुत्क्रमज्ये तदूने त्रिज्ये वा कोटिदोष्णोः क्रमज्ये दोः कोटिज्या वर्गहीनौ त्रिभज्या वर्गौ मूले वा तयोः कोटिदोर्ज्ये एवं द्विज्या क्रांति जीवे मिथस्थो दृग्ज्या शंकु यच्छुतिर्वा त्रिभज्या। इयं तावत् परंपरा वर्तते। एषु श्लोकेषु आचार्येण प्रतिपादितं यत् मंदोच्चात् मध्यमग्रहः विशोधनेन मंदकेन्द्रं भवति। अर्थात मंदोच्चात् यावन्मितः दूरः ग्रहः भवति तावन्मितस्य दूरत्वस्थानस्य संज्ञा मंदकेन्द्ररूपा। तथैव शीघ्रोच्चात् स्थानात् शीघ्रकेन्द्रस्यानयनं कर्तुं शक्यते। अर्थात शीघ्रोच्चात् मध्यमग्रहं विशोधनेन ग्रहः विशोधनेन यत् समायाति तत् शीघ्रकेन्द्रं भवति। तुलादिमेषादि केन्द्रे क्रमशः तयोः धननत्ववशात् मंदफलमपि क्रमशः धनर्णं भवति। एवञ्च शीघ्रफले एतद् विपरीतं भवति। अर्थात तुलादिमेषादि केन्द्रे शीघ्रफलं क्रमशः ऋणधनं भवति। एकस्मिन् वृत्ते यानि चत्वारि पदानि सन्ति तत्र युगायुग्म संज्ञा विहिता। अयुग्मे पदे गतचापस्य ज्या भुजज्या, युग्मे पदे गम्यचापस्य ज्या भुजज्या भवति। जानन्ति भवन्तः सर्वदा भुजकोट्योः सम्बन्धः नवत्यंशसमः भवति। अतः नवत्यंशैः भुजं विशोधनेन कोटिः भवति, नवत्यंशैः कोटिः विशोधनेन भुजं भवति। चापस्य ज्यारूपं क्रमज्या भवति। यदि चापस्य ज्या अस्माभिः ज्ञातव्या तर्हि सा ज्ञा एव ज्या एव क्रमज्या भुजज्या इत्युच्यते। भुजकोटिज्ये क्रमशः त्रिज्यया विशोधनेन भुजकोट्युत्क्रमे भवतः। अयं तु सामान्यः नियमः अस्माभिः सरलतया ज्ञातुं शक्यते। उच्चो नाम प्रतिमाण्डलिकः प्रदेशविशेषः इति भगणाध्याये भास्कराचार्येण व्याख्यातम्। तत्र मध्यमग्रह समन्वयेन मंदोच्चं मंदस्फुट संबंधेन शीघ्रोच्चम्। अतः मध्यो हि मंद प्रतिमंडले स्वे मंदस्फुटोद्रात् प्रतिमंडले च इत्युक्त्या ग्रहगोल केन्द्रात् मंद प्रतिवृत्त केन्द्रगामी सूत्र संसक्त मंद प्रतिवृत्ते मंदोच्चस्य स्थिति सद्या मंदोच्चात् मध्यम ग्रहावधि मंद प्रतिवृत्तीयं चापं मंद केन्द्रं भवति। एवं भूमि मध्यात् ग्रहगोल मध्यम यावन्नीयमान सूत्र संसक्त शीघ्र प्रतिमंडले शीघ्रोच्चस्य भ्रमणात् मंदस्पष्ट ग्रहात् शीघ्रोच्चावधं तद वार्तिकं नाम शीघ्र केन्द्रम्। अत्र अनयोः स्वस्वफलानयने मध्यस्थत्वेन तत्तत् केन्द्रत्व व्यपदेशोत्था भवति। अतएव आचार्य भास्करेण स्पष्टतया उक्तं मृदुच्चेन हीनो ग्रहो मंद केन्द्रं चलोच्चं ग्रहोणं भवेत् शीघ्र केन्द्रम्। अर्थात् शीघ्र केन्द्रस्य मंद केन्द्रस्य च ज्ञानं क्रमेण शीघ्रोच्च मंदोच्च माध्यमेन भवति। अथ ग्रहगोल केन्द्रात् मध्यमग्रहगत सूत्रे स्वकक्षा मंडले मध्यमग्रहा नित्यं मंदफलान्तरितं मंदस्फुटो ग्रहो तिष्ठति।
तत्र यदि अस्माभिः स्वोच्चरेखायाः तुल्यान्तरितरेखायां तदकोट्यभिधायां तत् प्रतिमण्डले मध्यमग्रहस्य साधनं विधीयते तर्हि मध्यान्मन्दस्फुटग्रहगतसूत्रसंसक्तकक्षामण्डले शीघ्रफलान्तरितप्रदेशे स्पष्टः ग्रहः भवति। अत्रापि उच्चरेखायाः समानान्तरितरेखायां स्फुटकोट्यभिधायां कक्षामण्डले मन्दस्फुटः ग्रहः भवति। तेन मध्यमं मन्दस्फुटान्तरं मन्दफलं स्फुटमन्दस्फुटान्तरं च शीघ्रफलं स्यात्। अतएव मध्यमग्रहात् मन्दफलद्वारकः मन्दस्फुटः तथा मन्दस्फुटज्ञानात् शीघ्रफलद्वारकः स्पष्टग्रहः भवति। किं वा उक्तं गोलाध्याये शीघ्रनीचोच्चवृत्तस्य मध्यस्थितिं ज्ञातुमादौ कृतं कर्म मान्दं ततः कीटबोधाय शीघ्रं मिथः संस्कृते। अनेन प्रकारेण शीघ्रमन्दकेन्द्रस्य उत्पत्तिः आचार्येण प्रतिपादिता। अथ मध्यम मन्दस्फुटयोः अन्तराभावे मन्दफलस्य अभावः स च कोटिकर्णयोः एकत्वे सम्भवति। तत्रैव सम्भवति यतो हि तत्रैव तयोः सद्भावः भवति। तयोः एकत्वं तु मन्दोच्चे एव भवति। तेन मन्दोच्चे मन्दफलाभावः शीघ्रोच्चे शीघ्रफलाभावः अर्थात् मन्दोच्चात् प्रागपरिग्रहे मन्दफलं तथा शीघ्रोच्च शीघ्रफलं स्यात्। तत्र मन्दफल साधनार्थं मान्दं कर्म विधीयते, शीघ्रफल ज्ञानाय शीघ्रं कर्म भवति। मंदफल साधनार्थं मंदोच्चस्य आवश्यकता, शीघ्रफल साधनार्थं शीघ्रोच्चस्य आवश्यकता। यथा क्षेत्रे पश्यन्तु भवन्तः, दूरत्व स्थानं भूकेन्द्रं क बिन्दुः अस्ति, तस्मात् क बिन्दुः दूरत्व ग्रहस्थानं तस्य मंदोच्च स्थानं उत वा शीघ्रोच्च स्थानं भवितुमर्हति। सर्वतः निकटतमः स्थान विशेषम् अस्माभिः मंदनीचं शीघ्रनीचं वा कथ्यते। अनेनैव प्रकारेण मंदोच्च मंदनीचयोः ज्ञानम् अस्माभिः क्रियते। तेन भवति किम्? तेन भवति ग्रहगतौ अन्तरं समायाति। यथा क्षेत्रेऽस्मिन् मन्दप्रतिवृत्ते मध्यमग्रहः, कक्षावृत्ते मध्यमग्रहः, सर्वेषाम् अवयवानां सरलतया दर्शनम् अस्माभिः कर्तुं शक्यते। चतुर्षु पदेषु प्रथमे पदे ग्रहस्य का स्थितिः, द्वितीये पदे ग्रहस्य का स्थितिः, चतुर्थे पदे ग्रहस्य का स्थितिः इति ज्ञानम् अस्माभिः सरलतया कर्तुं शक्यते। तत्र चतुर्थे पदेपि सर्वेषां ग्रहाणां का स्थितिः इति ज्ञातुं शक्यते सरलतया। अत्र प्रथम द्वितीय पदयोः मन्दफलस्य ऋणत्वं, तृतीय चतुर्थ पदयोः तस्य धनत्वं भवति। मंदोच्चस्थानात् नीचस्थे यावत् वर्तमाने मध्यमग्रहे मंदकेन्द्रस्य मंदोच्चग्रहान्तररूपरस्य मेषादिषडकान्तर्गतत्वात् मंदफलेन रहितः मध्यमग्रहः मंदस्फुटः भवति। किमर्थं भवति? यतो हि मध्यमग्रहापेक्षया उच्चस्य आकर्षणं विपरीतं भवति। तेन मध्यमग्रहात् पृष्ठे भवति स्पष्टग्रहः। अतः मंदस्फुटग्रह साधनार्थं फलं निर्णयं कर्तव्यम्। एवं नीचात् तदुच्चावधिस्थिते मध्यमग्रहे तत केन्द्रस्य तुलादि अषट्कान्तरे वर्तमानत्वेन मंदफलेन सहितः मध्यमग्रहः मंदस्फुटः स्यात् इति सामान्यः नियमः। शीघ्रफलानयने तु यथोक्त्या प्रतिमण्डल कक्षामण्डले विरच्य फलस्य धनऋणोपत्तिं दर्शयेत्। तत्र शीघ्रोच्चस्थाने शीघ्रफलस्याभावात् तदनन्तरं तत्सद्भावाच्च मध्यमग्रहः स्वशीघ्रोच्च परिकल्पगतित्वेन प्रतिवृत्ते पश्चात् अवलम्बते। तेन शीघ्रोच्चान् नीचं यावत् शीघ्रकेन्द्रस्य ग्रहोच्चान्तररूपस्य मेषादिषट्कान्तर्गतत्वं शीघ्रफलस्य धनत्वं चोपद्यते। एवं नीचात् उच्चं यावत् अस्माभिः नीचम् उच्चात् यावत् तस्य ज्ञानमपि सरलतया कर्तुं शक्यते। तत्र केन्द्रस्य तुलादिगतत्वं शीघ्रफलस्य ऋणत्वं सिद्ध्यति। अतएव तुलाजादिकेन्द्रयोः मन्दफलस्य धनऋणत्वं शीघ्रफलस्य धनत्वं च सिद्ध्यति। तदुक्तं सिद्धान्तशिरोमणौ तुलाजादिकेन्द्रे फलं स्वर्णमेवं मृदुज्ञेयमस्मदविलोमं च शीघ्रम्।
गृहस्तावदेव तस्य धनात्मक ऋणात्मकं वा फलं भवति। तत्र पूर्वाभिमुखाकर्षणेन धनं पराभिमुखापकर्षणेन ऋणमित्यर्थः। तद्यथा उक्तं सूर्यसिद्धान्ते ग्रहात् प्राग्भगणार्धस्थः प्राङ्मुखं कर्षति ग्रहम् उच्चसंज्ञो परार्धस्तदवन् पश्चान्मुखं ग्रहम् स्वोच्चापकृष्टा भगणैः प्राङ्मुखं यान्ति यद्ग्रहाः तत्तेषु धनमित्युक्तं फलं पश्चान्मुखेश्वरणम्। पुनरग्रे यदि विचार्यते तर्हि चक्रकलाङ्कितस्य वृत्तस्य 4 पदानि तत्र प्रथमपादपद्म युग्मसंज्ञं द्वितीयं युग्मसंज्ञकम्, प्रथमम् अयुग्मसंज्ञकं द्वितीयं युग्मसंज्ञकं तृतीयम् अयुग्मसंज्ञकं चतुर्थं युग्ममिति प्रत्येकस्मिन् पदे 90 शतकलाः भवन्ति। यथा अस्मिन् क्षेत्रे पश्यन्तु एकस्य वृत्तस्य 4 खण्डानि विधाय 4 खण्डेषु गृहसाधनं कर्तुं शक्यते। ततः किं भवति, यदि अग्रे गच्छामः तदानीम् अस्माभिः स्पष्टतया द्रष्टुं शक्यते अस्मिन् वृत्ते लम्बरूपाभ्यां व्यासाभ्यां 4 समानानि साजात्यक्षेत्राणि जायन्ते। तत्र प्रथमं पदम् अयुग्मसंज्ञकं द्वितीयं युग्मसंज्ञकम्। अत्र यदि प्रथमपदे व बिन्दुः यदि अस्माभिः ग्रहबिन्दुः कल्प्यते तर्हि अवगतचापं भुजरूपं तथा च व च ऐषचापं कोटिरूपम् अस्ति। अतः वन इति प्रथमस्य तत्र गतचापस्य भुजज्या वम इति अस्माभिः व च ऐषचापस्य कोटिज्या। अनेनैव प्रकारेण चतुर्षु पदेषु यथा तृतीये पदे चतुर्थे पदे च अस्माभिः ज्ञातुं शक्यते। अतः सर्वत्र पदभेदेन भुजकोट्योः व्यवस्थायां भेदः समायाति। सरलतया यदि ज्ञातुं शक्नुमः तर्हि विलोमेन 2 कोटिज्ये अपि भवतः, अर्थात् भुजस्य ज्ञानं भुजसापेक्षं कोटेः ज्ञानं कोटिसापेक्षा। परन्तु पदव्यवस्थया भुजकोटिज्ञानं भिन्नं भिन्नं भवति। ग्रहात् केन्द्रावधि समारभ्य यावत्पर्यन्तं ग्रहः चलति तावत्पर्यन्तं भुजः भवति, यावत्पर्यन्तं ग्रहः अवशिष्यते सा कोटिः भवति। भुजकोट्योः ज्ञाने किञ्चित् आन्तरिकत्वमस्ति। यतोहि आधुनिकगणितपरम्परायां तु वृत्तस्य 4 खण्डेषु प्रथमपदम् अस्माभिः विपरीतरीत्या स्वीकृतमस्ति। तत्र अस्य पदस्य व्यवस्थया किं भवति, यत् ग्रहाणां कस्मिन् पदे स्थितिः वर्तते इति ज्ञानम् अस्माभिः कर्तुं शक्यते। यदि अस्माकं ग्रहः द्वितीये पदे अस्ति तर्हि तस्य स्थितिः भिन्ना भविष्यति। यदि चतुर्थे पदे तस्य स्थितिः वर्तते तर्हि तस्य स्थितिः भिन्ना भवति। अनेन प्रकारेण अस्य महती चर्चा सिद्धान्ते प्राप्यते। भारतीय ज्योतिष परम्परायां भुजकोट्योः विस्तृतं विवेचनं वासुदेव शास्त्रिणा सरल त्रिकोणमितौ पंडित बलदेव मिश्रेण च सरल त्रिकोणमितौ विशेषतया विहिता। तत्र 4 पदेषु केन प्रकारेण तस्य विभाजनं कर्तव्यं, कथं ज्या कोटिज्या स्पर्शादीनां कोटिस्पर्शादीनां ज्ञानं कर्तव्यम् इति विस्तृता चर्चा तत्र कृता। ज्यायाः ज्ञानवशादेव भुजज्ञानं यदि अभीष्टं तर्हि अस्माभिः ग्रहलाघवकारेण अस्माभिः तत्र ग्रन्थे केन प्रकारेण पदव्यवस्थया भुजकोटिज्ञानं कर्तव्यम् इत्येकं विशिष्टं सूत्रं तेन तत्र प्रतिपादितम्। आचार्यगणेशदैवज्ञेन ग्रहलाघवे प्रथमे एव श्लोके रविचन्द्रस्पष्टाधिकारे प्रोक्तं यत् दोस्त्रिभुवनं त्रिभोर्ध्वं विशेष्यं रसैः त्रिभुवनं त्रिभोर्ध्वं विशेष्यं रसैः कोस्त्रिकोणं त्रिभोर्ध्वं कोटिरेकैककं स्यात् त्रिभुवनं पदम्। एवं यदि ग्रहस्य मानं द्वितीये पदे अस्ति तर्हि तत्र अस्माभिः केन प्रकारेण कर्तव्यं,
प्रथमे पदे यदि अस्ति तर्हि साक्षात्तया तस्यैव ग्रहस्य भुजत्वं गणनीयं। द्वितीये पदे यदि ग्रहः अस्ति तर्हि षड्राशिभ्यः तस्य मानं वियोगः कर्तव्यं। किं वा तृतीये पदे यदि ग्रहः अस्ति तर्हि नवराशितः तस्य षड्राशिः ततः न्यूनीकरणीया। यदि नवराशितः अधिकः ग्रहमानम् अधिकम् अस्ति तर्हि 12 राशिभ्यः विशोध्य तत्र भुजसाधनं कर्तव्यम्। अतः भुजकोटिसाधनं न केवलं सिद्धान्तपरम्परायाम् अपितु करणपरम्परायामपि महत्त्वपूर्णम्। अतः सारांशतया वयं वक्तुं पारयामः यत् सर्वे ग्रहाः स्वस्वकक्षायां प्रतिदिनं दैनिकगत्या भ्रमन्ति। तेषां विभाजनं 4 पदेषु एकस्मिन्नेव वृत्तम् अस्माभिः कृतमस्ति। तत्र प्रथमे तृतीये पदे गतचापस्य ज्या भुजः, द्वितीये चतुर्थे पदे गम्यचापस्य ज्या भुजः, अर्थात विषमे पदे गतचापस्य ज्या भुजः, गम्यचापस्य ज्या कोटिः, समे पदे गम्यचापस्य ज्या भुजः, गतचापस्य ज्या कोटिः। भुजात् भुजकोट्योः सम्बन्धः 90° अतः 90° यदि भुजं विशोध्यते तर्हि कोटिः विशोध्यते तर्हि भुजः समायाति। भुजकोटिज्ये यदि त्रिज्यया विशोध्यन्ते तर्हि क्रमशः भुजकोट्युत्क्रमज्ये भवतः। अयं तु भिन्नः विषयः। तत्र भुजकोटिज्यावशादेव मूलत्वेन मन्दशीघ्रफलादीनां साधनं भवति। तेनैव मन्दशीघ्रफलेन ग्रहाणां स्पष्टीकरणं भवति। तेनैव स्पष्टग्रहेण शुभाशुभफलनिर्धारणं भवति। अतः भुजकोटिज्ञानम् अत्यन्तं महत्त्वपूर्णं वर्तते इत्युक्त्वैव विरम्यते अस्य अध्यायस्य संहारेण। जयतु भारतं, जयतु संस्कृतं। धन्यवादः।